ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच। एवं विप्रकृतो राजन् बलिर्भगवतासुरः भिद्यमानोऽप्यभिन्नात्मा प्रत्याहाविक्लवं वचः। बलिरुवाच। यद्युत्तमश्लोक भवान् ममेरितं वचो व्यलीकं सुरवर्यमन्यते। करोम्यृतं तन्न भवेत् प्रलम्भनं पदं तृतीयं कुरु शीर्ष्णि मे निजम्। बिभेमि नाहन्निरयात् पदच्युतो न पाशबन्धाद्व्यसनाद्दुरत्ययात्। नैवार्थकृच्छ्राद्भवतो विनिग्रहादसाधुवादाद्भृशमुद्विजेयथा। पुंसां श्लाघ्यतमं मन्ये दण्डमर्हत्तमार्पितम् यन्न माता पिता भ्राता सुहृदश्चादिशन्तिः। त्वन्नूनमसुराणान्नः पारोक्ष्यः परमो गुरुः यो नोऽनेकमदान्धानां विभ्रंशं चक्षुरादिशत्। यस्मिन् वैरानुबन्धेन रूढेन विबुधेतराः बहवो लेभिरे सिद्धिं यामुहैकान्तयोगिनः। तेनाहं निगृहीतोऽस्मि भवता भूरि कर्मणा बद्धश्च वारुणैः पाशैर्नातिव्रीडेन च व्यथे। पितामहो मे भवदीयसम्मतः प्रह्राद आविष्कृतसाधुवादः भवद्विपक्षेण विचित्रवैशसं सम्प्रापितस्त्वत्परमस्वपित्रा। किमात्मनानेन जहाति योऽन्ततः किं रिक्थहारैः स्वजनाख्यदस्युभिः। किं जायया संसृतिहेतुभूतया मर्त्यस्य गेहैः किमिहायुषो व्ययः। इत्थं स निश्चित्य पितामहो महानगाधबोधो भवतः पादपद्मम् ध्रुवं प्रपेदे ह्यकुतो भयञ्जनाद्भीतः स्वपक्षक्षपणस्य सत्तमः। अथाहमप्यात्मरिपोस्तवान्तिकं दैवेन नीतः प्रसभन्त्याजितश्रीः। इदं कृतान्तान्तिकवर्तिजीवितं यया ध्रुवं स्तब्धमतिर्न बुध्यते। श्रीशुक उवाच। तस्येत्थं भाषमाणस्य प्रह्रादो भगवत्प्रियः आजगाम कुरुश्रेष्ठराकापतिरिवोत्थितः। तमिन्द्रसेनः स्वपितामहं श्रिया विराजमानं नलिनायते क्षणं प्रांशुं पिशङ्गाम्बरमञ्जनत्विषं प्रलम्बबाहुं सुभगं समैक्षत। तस्मै बलिर्वारुणपाशयन्त्रितः समर्हणन्नोपजहार पूर्ववत्। ननाममूर्ध्नाश्रुविलोललोचनः सव्रीडनीचीनमुखो बभूवः। स तत्र हासीनमुदीक्ष्य सत्पतिं सुनन्दनन्दाद्यनुगैरुपासितम् उपेत्य भूमौ शिरसा महामनाननाममूर्ध्ना पुलकाश्रुविक्लवः। प्रह्राद उवाच। त्वयैव दत्तं पदमैन्द्रमूर्जितं हृतं तदेवाद्य तथैव शोभनं मन्ये महानस्य कृतो ह्यनुग्रहो विभ्रंशितो यच्छ्रिय आत्ममोहनात्। यया हि विद्वानपि मुह्यते यतस्तत्को विचष्टे गतिमात्मनो यथा। तस्मै नमस्ते जगदीश्वराय वै नारायणायाखिललोकसाक्षिणे। श्रीशुक उवाच। तस्यानुशृण्वतो राजन् प्रह्रादस्य कृताञ्जलेः हिरण्यगर्भो भगवानुवाच मधुसूदनं। बद्धं वीक्ष्य पतिं साध्वी तत्पत्नी भयविह्वला प्राञ्जलिः प्रणतोपेन्द्रं बभाषे वाङ्मुखी नृपा। विन्ध्यावलिरुवाच। क्रीडार्थमात्मन इदं त्रिजगत्कृतं ते स्वाम्यन्तु तत्र कुधिजोपर ईश कुर्युः। कर्तुः प्रभोस्तव किमस्य त आवहन्ति त्यक्तह्रियस्त्वदवरोपितकर्तृवादाः। ब्रह्मोवाच। भूतभावनभूतेश देवदेव जगन्मय मुञ्चैनं हृतसर्वस्वन्नायमर्हति निग्रहम्। कृत्स्नातेनेन दत्ता भूर्लोकाः कर्मार्जिताश्च ये निवेदितं च सर्वस्वमात्मा विक्लवयाधिया। यत्पादयोरषठधीः सलिलं प्रदाय दूर्वाङ्कुरैरपि विधाय सतीं सपर्याम् अप्युत्तमां गतिमसौ भजते त्रिलोकीं दाश्वानविक्लवमनाः कथमार्तिमृच्छेत्। श्रीभगवानुवाच। ब्रह्मण्यमनुगृह्णामि तद्विशो विधुनोम्यहम् यन्मदः पुरुषस्तब्धो लोकं माञ्चावमन्यते। यदा कदाचिज्जीवात्मा संसरन् निजकर्मभिः नानायोनिष्वनीशोऽयं पौरुषें गतिमाव्रजेत्। जन्मकर्मवयोरोपविद्यैश्वर्यधनादिभिः यद्यस्य न भवेत् स्तम्भस्तत्रायं मदनुग्रहः। मानस्तम्भनिमित्तानां जन्मादीनां समन्ततः सर्वश्रेयः प्रतीपानां हन्तमुह्येन्न मत्परः। एष दानवदैत्यानामग्रणीः कीर्तिवर्धनः अजैषीदजयां मायां सीदन्नपि न मुह्यति। क्षीणरिक्थश्च्युतस्थानात् क्षिप्तो बद्धश्च शत्रुभिः ज्ञातिभिश्च परित्यक्तो यातनामनुयापितः। गुरुणा भर्त्सितः शब्दो जहो सत्यन्न सुव्रतः छलैरुक्तो मया धर्मो नायं त्यजति सत्यवाक्। एष मे प्रापितस्थानं दुष्प्रापममरैरपि सावर्णेरन्तरस्यायं भवितेन्द्रो मदाश्रयः। तावत् सुतलमध्यास्तां विश्वकर्मविनिर्मितं यन्नाधयो व्याधयश्चक्लमस्तन्द्रापराभवः। नोपसर्गानि वसतां सम्भवन्ति ममेक्षयाम् इन्द्रसेन महाराजया हि भो भद्रमस्तु ते। सुतलं स्वर्गिभिः प्रार्थ्यं ज्ञातिभिः परिवारितः। न त्वामभिभविष्यन्ति लोकेशाः किमुतापरे त्वच्छासनातिगान् दैत्यांश्चक्रं मे सूदयिष्यति। रक्षिष्ये सर्वतोऽहं त्वां सानुगं सपरिच्छदं सदा सन्निहितं वीर तत्र मां द्रक्ष्यते भवान्। तत्र दानवदैत्यानां सङ्गात्ते भाव आसुरः दृष्ट्वा मदनुभावं वै सद्यः कुण्ठो विनङ्क्ष्यति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे वामनप्रादुर्भावे बलिवामनसंवादो नाम द्वाविंशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।